श्री गौरी नवरत्न मालिकास्तवः वाणीं जितशुकवाणीं मलिकुलवेणीं भवाम्बुधिद्रोणीं वीणाशुकशिशुपाणिं नतगीर्वाणीं नमामि शर्वाणीं कुवलयदलनीलाङ्गीं कुवलयरक्षैकदीक्षितापाङ्गीं लोचनविजितकुरङ्गीं मातङ्गीं नौमि शङ्करार्धाङ्गीं कमलां कमलजकान्तां कलसारसदत्तकान्तकरकमलां करयुगलविधृतकमलां विमलां कमलाङ्कचूडसकलकलां सुन्दरहिमकरवदनां कुन्दसुरदनां मुकुन्दनिधिसदनां करुणोज्जीवितमदनां सुरकुशलाया सुरेषु कृतदमनां अरुणाधरजितबिम्बां जगदम्बां गमनविजितकादम्बां पालितसुतजनकदम्बां पृथुलनितम्बां भजे सहेरम्बां शरणागतजनभरणां करुणावरुणालयाब्जचरणां मणिमयदिव्याभरणां चरणां भोजातसेवकोद्धरणां तुङ्गस्तनजितकुम्भां कृतपरिरम्भां शिवेन गुहडिम्भां दारितशुम्भनिशुम्भां नर्तितरम्भां पुरोविगतदम्भां नतजनरक्षादीक्षां दक्षां प्रत्यक्षदैवताध्यक्षां वाहीकृतहर्यक्षां क्षपितविपक्षां सुरेषु कृतरक्षां धन्यां सुरवरमान्यां हिमगिरिकन्यां त्रिलोकमूर्धन्यां विहृतसुरद्रुमवन्यां वेद्मि विना त्वां न देवतामन्यां एतां नवमणिमालां पठन्ति भक्त्येह ये पराशक्त्या तेषां वदने सदने नृत्यति वाणी रमा च परममुदा।